इदानीम् एकां क्रीडां क्रीडामः। क्रीडायाः नाम अस्ति नदी तीरम्। नदी मध्ये अस्ति, वयं तीरे स्मः। इदानीं चिन्तयामः, वयं नदी तीरे स्मः। अतः नदी वदामि चेत् अग्रे कूर्दनं कुर्मः, तीरं वदामि चेत् पृष्ठे कूर्दनं कुर्मः। सूचना अस्ति, यथा अहं वदामि तथा कुर्मः, यथा अहं करोमि तथा न कुर्मः। अस्तु, इदानीम् एवं कुर्मः। मातरम्। वन्दे मातरम्। जयतु संस्कृतम्। जयतु भारतम्। जयतु संस्कृतम्। जयतु भारतम्। मातरम्। जयतु संस्कृतम्। जयतु भारतम्। वन्दे मातरम्। नदी तीरम्। नदी तीरम्। तीरम् भवान् गच्छतु। तीरं तीरं नदी तीरं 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 नदी नदी तीरं। तीरं नदी भवान् गच्छतु। तीरं तीरं भवान् गच्छतु। भवान् भवान् गच्छतु। तीरं नदी तीरं नदी तीरं नदी तीरं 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 नदी तीरं नदी तीरं नदी तीरं। भवती गच्छतु। नदी नदी तीरं। भवती गच्छतु। अस्यां क्रीडायाम् एषा विजयिनी अभवत्। एषा एव आसीत् नदी तीरं क्रीडा। आनन्दं प्राप्तं न वा? इदानीम् एषा क्रीडा समाप्ता। वन्दे मातरम्। वन्दे मातरम्। वन्दे मातरम्।